ॐ ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम् यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रभासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः रमापतिपदाम्भोज परिस्फुरति मानसम् सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मान् परम भागवतान् स्मरामि ॐ नमो भगवते वासुदेवाय जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदा यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यम् परम् धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणाम् सताम् वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदानृणां सेव करुणा सिन्धुः बोधितात्मा गुरुर्मम तस्मै श्री वासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः
संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथं मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मदज्ञानं विनाशय पीताम्बरकरः विराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि वातालयेशमनिशं हृदि भावयामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavat Mahapuran session. We are in Canto 2 and we are about to finish the 9th chapter and get into the last chapter of this canto and complete Vidya Skandha also with his Krupa. What a milestone. So we have seen first 36 mantras. I think it was Sajivji's chance to chant and he couldn't get that time. So you'll complete last week's chant also and then we'll start with you only, Sajivji, to do this week's chanting. And we had seen the Chatushloki Bhagavat and we had paused over there. So we'll just read those 4 verses and get into the next. So it is Shri Bhagavanuvacha Ahamevasamevaagre Nanyadhyat sadasat param Paschadaham yadetatcha Yo vashishyeta sosmyaham Ritertham yat pradiyeta Na pradiyeta chatmani Tadvidyadatmano maya Yatha bhaso yatha tamaha यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा. I hope you all have started memorizing these 4 verses. Anybody completed memorizing? Okay, still work in progress. Okay, no more. Never mind, we have time. What all to do now? You started Topikaran also, and now this also you are asking how it will happen. You're keeping us on our toes, Varshaji. Again, it's not, no, it is he who prompts the thoughts. He is the one who is the culprit. Even I don't know to do Topikaran. Today only I got it and I was so excited for the last 3 verses. I was getting better. So if I think everybody else is wondering what's happening, this is for the Narayaniam memorization where we have to do namaskaras at the 19th Dashakam. So today somehow the Lord has prompted that now anyways you all are doing 11 namaskaras, just do the Topikaran. Topikaran is your right thumb is holding your left lobe between the index finger and the left is holding. And then you go right down to the ground and then you stand up. That's the way of doing a namaskar. So, and the right hand should come outside also. And it should be, the thumb should also stay out and and you should pull your ears down to the ground. And you also should go down with the ears. So the olden days punishment, which now the West calls it as super brain yoga, but it is to, because we are doing a big project of memorizing last 10 Dashakams of Narayaniam. Within that, out of 10, we are doing the first one itself. And there we knew that what we have to expect. So a thought prompted that if we want something bigger thing, we'll have to do bigger exercise for the brain to accommodate the verses. So we are doing Topikaran. Those who are not even memorizing, doesn't matter. We all can still do the Topikaran for these Chatushloki Bhagavat that we have just read.
I am reading this Chatushloki Bhagavad daily during my puja time, Varshaji, and today I missed to do it. Thankfully, made me chant. Oh, okay. So nice of you to do that daily. So nice. Yes, we have to chant this as a daily thing. It's as good as chanting whole Bhagavad in 4 verses. Okay, so Sajid ji for backlog to clear up last week and then this week's as well. And others can raise hands, those who want to volunteer. When we talked about Topikaran, one more thing is there that when you go down, like now we are not able to go down and all we are saying, but when we go down and when we get used to it, then the next level of Topikaran is your elbow also has to touch the ground. That much down you go. And there are people who do that. So we can aim. So this is not yet over. It's just beginning that we go right down to. So at the moment, let's be able to go down and raise up 11 times. But since the namaskaras became so easy and nobody is panting anymore during the namaskara, so like that, this will also become easy. We have got so many months to do, right? Because we are going to add up this into our daily chanting. And then the next one will come. So by that time, we all will be expert in Topikaran. And after that, we can plan to touch our elbow also to the ground. So let us go ahead. So we are doing 9.37 onwards, complete the ninth chapter, and then get into the 10th chapter as well. Okay, let's start. Shri Shuka Uvacha श्रीशुक उवाच Sampradisyaiva सम्प्रदिश्यैवमजनः जनानां परमेष्ठिनम् जनानां परमेष्ठिनम् पश्यतस्तस्य तद्रूपम् पश्यदस्तस्य तद्रूपम् आत्मनोऽन्यरुणद्धरिः आत्मनोऽन्यरुणद्धरिः अन्तर्हितेन्द्रियार्थाय अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः हरये विहिताञ्जलिः सर्वभूतमयो विश्वम् सर्वभूतमयो विश्वम् ससर्जेदंस पूर्ववत् ससर्जेदंस पूर्ववत् प्रजापतिर्धर्मपतिः प्रजापतिर्धर्मपतिः एकदा नियमान् यमान् एकदा नियमान् यमान् भद्रं प्रजानामन्विच्छन् भद्रं प्रजानामन्विच्छन् आतिष्ठत् स्वार्थकाम्यया. आतिष्ठत् स्वार्थकाम्यया. You can do these three. We'll do the in group of threes. श्रीशुक उवाच Shuka, सम्प्रदिश्य shuka, shu शुक short. श्रीशुक उवाच सम्प्रदिश्यैवमजनः जनानां परमेष्ठिनं पश्यतस्तस्य तद्रूपम् आत्मनोऽन्यरुणद्धरिः अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः सर्वभूतमयो विश्वम् ससर्जेदंस पूर्ववत् प्रजापतिर्धर्मपतिः एकदा नियमान् यमान् भद्रं प्रजानामन्विच्छन् आतिष्ठत् स्वार्थकाम्यया. Good. तन्नारदः प्रियतमः तन्नारदः प्रियतमः रिक्थादानामनुव्रतः रिक्थादानामनुव्रतः शुश्रूषमाणशीलेन शुश्रूषमाणशीलेन प्रश्रयेण दमेन च प्रश्रयेण दमेन च मायां विविदिशन् विष्णोः मायां विविदिशन् विष्णोः मायेशस्य महामुनिः मायेशस्य महामुनिः महाभागवतो राजन् महाभागवतो राजन् पितरं पर्यतोषयत्
पितरं पर्यतोषयत् तुष्टन्निशाम्य पितरम् तुष्टन्निशाम्य पितरम् लोकानां प्रपितामहम् लोकानां प्रपितामहम् देवर्षिः परिपप्रच्छ देवर्षिः परिपप्रच्छ भवान् यन्मानुपृच्छति भवान् यन्मानुपृच्छति हम्म, तौ नारदः प्रियतमः तौ तन् रिक्थादा सारी तन् रिक्थादानामुनव्रतः शुश्रूषमाणशीलेन प्रश्रयेण दमेन च मायां विविदिशन् विष्णोः मायेशस्य महामुनिः महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टन्निशाम्य पितरं लोकानां प्रपितामहम् देवर्षिः परिपप्रच्छ भवान् यन्मानुपृच्छति तस्माइदं भागवतम् तस्मा इदं भागवतं पुराणं दशलक्षणम् पुराणं दशलक्षणम् प्रोक्तं भगवता प्राह प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत् प्रीतः पुत्राय भूतकृत् पुत्राय पूषाट् नारदः प्राह मुनये नारदः प्राह मुनये सरस्वत्यास्तटे नृप सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमम् ध्यायते ब्रह्म परमम् व्यासायामित तेजसे व्यासायामित तेजसे यदुताहं त्वया पृष्टः यदुताहं त्वया पृष्टः वैराजात् पुरुषादिदम् वैराजात् पुरुषादिदम् यथासीत् तदुपाख्यास्ये यथासीतदुपाख्यास्ये प्रश्नानन्यांश्च कृत्स्नशः प्रश्नानान्यांश्च कृत्स्नशः अन्यांश्च प्रश्नान्यांश्च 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 One prashna. You say prashnan and then anyanshcha. प्रश्नानन्यांश्च कृत्स्नशः Correct. Om Tat Sat ॐ तत्सत् iti Srimad-Bhagavate Mahapurane इति श्रीमद्भागवते महापुराणे Paramahamsyam Samhitayam पारमहंस्यां संहितायां Dvitiyaskandhe Navamodhyayah Hari Om Tat Sat. द्वितीयस्कन्धे नवमोऽध्यायः हरि ओम् तत्सत् तस्मा इदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत् नारदः प्राह मुनये सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमं व्यासायामित तेजसे यदुत्ताहं त्वया पृष्टः वैराजात् पुरुषादिदं यथासीतदुपाख्यास्ये प्रश्नान्यान् अन्यांश्च कृत्स्नशः ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे नवमोऽध्यायः हरि ओम् तत्सत्. Shuka continued, having thus instructed Brahma, the supreme ruler of all created beings, the unborn Lord Sri Hari withdrew that form of his while the former stood gazing with wonder. Brahma, who represented all beings, bowed with joined palms to Sri Hari, who had now concealed his perceptible form,
and created this universe as before in the foregoing round of creation. Eager to secure the good of all created beings, Brahma, the Lord of creation and the protector of righteousness, once practiced the various forms of self-control yamas. There is asterisk. The Yoga Sutras aphorisms on yoga of Maharshi Patanjali enumerate the yamas and niyamas as below. Ahimsa satyas ahimsa satyasteya brahmacharya parigraha yamaha. Ahimsa ahimsa satya asteya brahmacharya aparigraha yamaha. Non-violence, truthfulness, non-heaving, continence, and non-accumulation of worldly possessions are 5 yamas. Okay, so various forms of self-control, that is yamas, and religious observances, that is niyamas, which is not given down over there, with a view to achieving at the end, which he regarded as his own purpose. During that period, O king, the great sage Narada, who was the most beloved of all his sons and eminent devotee of the Lord, and was eager to know from Brahma the Maya, the wonderful power of Bhagavan Vishnu, the Lord of Maya, waited upon him as an obedient servant and fully gratified his father by his good conduct. Sorry, there is some pop-up. By his good conduct, modesty, and self-control. Finding his father, the forebearer of the entire creation, pleased with him, the celestial sage humbly asked him the same questions that you have asked me. Delighted all the more by his questions, Brahma, the creator of beings, repeated to his son Narada the very Bhagavad Purana containing 10 distinctive features which was taught to him by the Lord himself. Narada, in his turn, O king, imparted the same to the sage Vyasa, my father, of boundless glory, while the latter was meditating on the Supreme Brahma on the bank of river Saraswati. I shall presently tell you in the form of the same Bhagavad Purana in reply to your questions on the subject how this universe emanated from the cosmic being and answer all your other questions too through the same Purana. Thus ends the 9th discourse in the book 2 of the great and glorious Bhagavad Purana, otherwise known as Paramahamsa Samhita. So Bhagwan to Brahmaji, Brahmaji to his son Naradji, Naradji to Vyasji, Vyasji to his son Shukji, and now Shukji is going to tell us. He's going to tell Parikshitji, and through that, Parikshitji is like, like Bhagwan and Arjuna Gita, like that Shukji and Parikshit, it's like that, and it is to us that we will get the knowledge. And then he will start describing what were the 10 features, what are the 10 features of Bhagavad and all that will come in the next chapter, first verse only. So, let's complete this chapter. Shri Shuka Uvacha Sampradishyaiva Majanaha Jananam Parameshtinam Vashyatastasya Tadrupam Atmanonyarunadharihi Antarhitendriyathaya हरये विहिताञ्जलिः सर्वभूतमयो विश्वं ससर्जेदं सपूर्ववत् प्रजापतिर्धर्मपतिः एकदा नियमान् यमान् भद्रं प्रजानामन्विच्छन् आतिष्ठत् स्वार्थकाम्यया तन्नारदः प्रियतमः ऋक्खादानामनुव्रतः शुश्रूषमाणशीलेन प्रश्रयेण दमेन च माया विविदिशन् विष्णोः मायेशस्य महामुनिः महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टं निशाम्य पितरं लोकानां प्रपितामहं देवर्षिः परिपप्रच्छ भवान्यन्मानु पृच्छति तस्मा इदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत् नारदः प्राह मुनये सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमं व्यासायमित तेजसे यदुताः त्वया पृष्टः वैराजात् पुरुषादिदं यथासीत् तदुपाख्यास्ये प्रश्नानन्यांश्च कृत्स्नशः ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
द्वितीयस्कन्धे नवमोऽध्यायः। हरि ओम् तत्सत्। श्रीकृष्णार्पणमस्तु। It is immense blessings. We are entering now into the final chapter of the second canto, and we'll finish the second canto also. Wow. Just few months ago, we were finding if it's finishing or not. Now, see, two cantos, and then we will fix a date for everybody's preparation on which day we should do it. I'll just refer it in a while, and I'll tell you before we end the class. Okay. Atha dashamodhyayah. Okay. Then the 10 characteristic features of Bhagavad is coming. Shri Shuka Vacha. श्रीशुक उवाच Atra sargo visargascha. अत्र सर्गो विसर्गश्च Thanam poshanamutayah. स्थानं पोषणमूतयः Manvantareshanukatha. मन्वन्तरेशानुकथा Nirodho muktirashrayah. निरोधो मुक्तिराश्रयः. So mark this verse and mark it for memorization, and we must know because this verse tells the 10 characteristics of the Quran. You can chant this. अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः. Correct. See in the meaning. Sarga, Visarga, Sthana, Poshana, Uti, Manvantara, Ishanukatha, Nirodha, Mukti, and Ashray. These are the 10 topics discussed in this Bhagavad Purana. Okay. So then what are those? We will get the meanings and all as we go ahead. But this much we should all basically know. So Mark it and keep. Shri Shuka Vacha Atra Sargo Visargascha Sthanam Poshanam Mutayah Manvantareshanukatha Nirodho Muktirashrayah. Manvantara Ishanukatha. That's something. Okay. Let's continue. Dashamasya Vishuddhyartham दशमस्य विशुद्ध्यर्थं Navānāmiha Lakshanam नवानामिह लक्षणं Varnayanti Mahatmanaha वर्णयन्ति महात्मानः Shrutenarthena Chanjasa श्रुतेनार्थेन चार्चाञ्जसा Bhutamatrendriyadhiyam भूतमात्रेन्द्रियधियां Janma Sarga Udarhataha जन्मसर्ग उदाहृतः Brahmano Gunavaishamyat ब्रह्मणो गुणवैषम्याद् Visargah Paurusha Smrutaha विसर्गः पौरुषस्मृतः Sthitervaikuntha Vijayaha स्थितिर्वैकुण्ठविजयः Poshanam Tadanugrahaha पोषणं तदनुग्रहः Manvantarani Saddharmaha मन्वन्तराणि सद्धर्मः Utayah Karma Vasanaha ऊतयः कर्मवासनाः Avataranucharitam अवतारानुचरितं Hareshchasyanuvartinam हरेश्चास्यानुवर्तिनां Satamisha Kathaः Proktaha सतामीशकथाः प्रोक्ताः नानाख्यानोपबृंहिताः नानाख्यानोपबृंहिताः. Okay. श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः. दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः
श्रुतेनार्थेन चाञ्जसा भूते भूतमात्रेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्यात् विसर्गः पौरुषस्मृतः स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि यत्सद्धर्मः ऊतयः कर्मवासनाः अवतारानुचरितं हरेश्चास्यानुवर्तिनां सतामीश कथाः प्रोक्ताः नानाख्यानोपबृंहिताः. Thank you, Sajid ji. Lataji, for next 5 verses. Virodhosyanushayanam निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः आत्मनः सह शक्तिभिः ते हित्वान्यथा रूपम् मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च आभासश्च निरोधश्च यतश्चाध्यवसीयते यतश्चाध्यवसीयते साश्रयः परं ब्रह्म साश्रयः परं ब्रह्म परमात्मेति शब्द्यते परमात्मेति शब्द्यते योऽध्यात्मिकोऽयं पुरुषः योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः सोऽसावेवाधिदैविकः यस्तत्रो भयविच्छेदः यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः पुरुषो ह्याधिभौतिकः एकमेकतरा भावे एकमेकतरा भावे यदा नोपलभामहे यदा नोपलभामहे त्रितयन्तत्रयो वेद त्रितयन्तत्रयो वेद स आत्मा स्वाश्रयाश्रयः स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्य पुरुषोऽण्डं विनिर्भिद्यः ओन्ली भिद्य ल्यबन्त ओके पुरुषोऽण्डं विनिर्भिद्य यदा सौ स विनिर्गतः यदा सौ स विनिर्गतः आत्मनो यनमन्विच्छन् आत्मनो यनमन्विच्छन् ओस्राक्षीच्छुचिः शुचिः Is it po or napo? Oh, okay. Apostraक्षी शुचिः निरोधोऽस्यानुशयनम् आत्मनः सशक्तिभिः मूर्तिर्हित्वान् यथा रूपम् स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाध्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः एकमेकतरा भावे यथा नोपलभामहे त्रितयन्तत्रयो वेद स आत्मा स्वाश्रयाश्रयः
पुरुषोऽण्डं विनिर्भित्य यदा सौ स विनिर्गतः आत्मनो यनमन्विच्छन् अपोस्त्राक्षीच्छुचिः Yes, thank you, Lataji. Men of true knowledge aver that the first 9 topics have been discussed in this Purana only in order to present a clear conception of the 10th or the last, that is the Ashraya, all supporting Brahma. This they have deduced in some cases from the actual words of the text itself and in other cases from their purport. The creation, in the reverse order, of the gross and the subtle elements, the senses of perception, and the organs of action, and the mind, the ego, and Mahatattva, due to the disturbance in the equilibrium of the 3 gunas or modes of Prakriti brought about by the will of God, has been spoken of as Sarga, and the creation of animate and inanimate beings by Brahma himself, born of the cosmic being, is called Visarga. Clear? What is Sarga? What is Visarga? Next, the triumph of the Lord, as revealed by the fact that the living beings created by him keep within their bounds, is known by the name of Sthiti. Clear? What is Sthiti? And the Lord's grace on his devotee is termed as Poshana. Okay. Again, the virtuous conduct of saintly Manus presiding over the different Manvantaras has been referred by the term Manvantaras. Okay. While the latent desires of the various creatures which lead to their bondage through interested action are known as Utis. Okay. Even so, the life accounts of the various manifestations of Sri Hari as well as of his saintly devotees, supplemented by various other stories, have been termed as Isha Kathas. Okay. Nirodha means the withdrawal of the individual soul with all its qualifications or adjuncts into the Lord subsequent to his retirement, falling into Yoga Nidra. And when the Jiva relinquishes its assumed character, doership, and realizes its true nature, Brahmanhood, they call it Mukti or emancipation of the soul. Finally, that from which are known to proceed the creation, preservation, and dissolution of the universe is what they call Ashraya, which is spoken of in the scriptures as the Supreme Brahma or the Supreme Spirit Paramatma. The same perceiving subject, the individual soul, which identifies itself with the sense of perception, also exists in the form of the deities presiding over the senses of perception, the sun god, etc., while the physical body, which distinguishes the senses from the deities presiding over them, serves as the condition upadhi of the individual soul. When it is clear that in the absence of any one of these, we cannot perceive the other two, it follows that he who knows all these 3 ashraya or support of all, and this latter has no other support than himself. Okay. So who is summarizing the chapter 10? They have to have a nice presentation. Heading, what it means and what it is, like that. Nice one, sharp can be made. श्रीशुक उवाच दशमस्य विशुद्ध्यर्थन् नवानामिह लक्षणम् वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा भूतमात्रेन्द्रियधियाम् जन्म सर्ग उदाहृतः ब्रह्मणो गुणवैषम्यात् विसर्गः पौरुषः स्मृतः स्थितिवैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्मः ऊतयः कर्मवासनाः अवतारानुचरितं हरेश्चास्यानुवर्तिना सतामीश कथाः प्रोक्ताः नानाख्यानोपबृंहिताः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपम्
स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाध्यवसीयते साश्रयः परं ब्रह्म परमात्मेति शब्दते योऽध्यात्मिकोऽयं पुरुषः सोऽसावेशवाधिदैविकः यतस्तत्रोभयविच्छेदः पुरुषो याधिभौतिकः एकमेक एकमेकतरा भावे यदा नोपलभामहे त्रितयं तत्र नो वेद सात्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्य यदासौ न विनिर्गतः आत्मनोऽयमन्विच्छन् पोसराक्षीच्छुचिः शुचिः Nikhila ji, next 5. तास्ववात्सीत् स्वसृष्टासु तास्ववात्सीत् स्वसृष्टासु सहस्रपरिवत्सरान् सहस्रपरिवत्सरान् तेन नारायणो नाम तेन नारायणो नाम यदापः पुरुषोद्भवाः यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च द्रव्यं कर्म च कालश्च स्वभावो जीव एव च स्वभावो जीव एव च यदनुग्रहतः सन्ति यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया न सन्ति यदुपेक्षया एको नानात्वमन्विच्छन् एको नानात्मवन्विच्छन् योगतल्पात् समुत्थितः योगतल्पात् समुत्स्थितः समुत्थितः समुत्थितः वीर्यं हिरण्मयं देवः वीर्यं हिरण्मयं देवः मायया व्यसृजत्रिधा मायया व्यसृजत्रिधा अधिदैवमथाध्यात्मम् अधिदैवमथाध्यात्मम् अधिभूतमिति प्रभुः अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यम् यथैकं पौरुषं वीर्यम् त्रिधा भिद्यत तच्छृणु त्रिधा भिद्यत तच्छृणु अन्तःशरीर आकाशात् अन्तः शरीर आकाशात् पुरुषस्य विचेष्टतः पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः ततः प्राणो महानसुः तास्ववात्सि स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानत्वम् एको नानत्वमन्विच्छन् नानात्व एको नानात्मवन्मिच्छन् योगतल्पात् समुत्थितः वीर्यो हिरण्मयं देवः मायया व्यसृजत्रिधा अधिदैवमत् way to break this अथाध्यात्मम् अधिदैव अथाध्यात्मम् अधिभूतम् अधिदैवमथाध्यात्मम् अधिभूतमिति प्रभुः यथैकं पुरुषं वीर्यं त्रिधा पौरुषम् विद्यत तच्छृणु हम्म, अन्तः शरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः Thank you, Nikhila ji. So when excuse me, the aforesaid cosmic being emerged from the egg-shaped universe and stood apart, he began to look out for a foothold for himself. And with this object in view, that being of pure intentions,
created the holy waters. Having evolved from the Supreme Person, also called as Nara, these waters were known as Nara, that which proceeds from Nara. And since he lived on these waters of his own creation for 1,000 celestial years, he became known as Narayana, he who resides in the Nara, he who resides in the Nara. The gross elements, the material of which this universe is made, karma, the destiny of the jivas, time, the mutability of matter, and the jivas exist only by his grace and cease to exist the moment he grows indifferent towards them. Awaking from his yoga nidra, Lord Narayana, who was all alone, now sought to multiply himself, and by the dint of his Maya, split up his effulgent seed body into three parts: Adhidaiva, Adhyatma, and Adhibhut. Here now, O Parikshit, how the unitary energy of the Lord came to be divided into three parts. तास्ववात्सीत् स्वसृष्टासु सहस्रपरिवत्सरात् तेन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानात्वमन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवः मायया व्यसृजत्रिधा अधिदैवमधाध्यात्मम् अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तःशरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः. ललिता नेक्स्ट 5. अनुप्राणन्ति यं प्राणाः अनुप्राणन्ति यं प्राणाः प्राणान्तं सर्वजन्तुषु प्राणन्तं सर्वजन्तुषु अपानन्तमपानन्ति अपानन्तमपानन्ति नरदेवमिवानुगाः नरदेवमिवानुगाः प्राणेन क्षिपता क्षुत्रुट् ट एंडिंग ट तृट् प्राणेन क्षिपता क्षुत्रुट् अंतरा जायते प्रभोः अन्तरा जायते प्रभोः पिपासतो चक्षतश्च पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नम् मुखतस्तालुनिर्भिन्नम् जिह्वा तत्रोपजायते जिह्वा तत्रोप because the power cut. I'm back again. Okay. Just from here. Jivha tatropajayate. जिह्वा तत्रोपजायते ततो नानारसो जज्ञे. ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते. जिह्वयायोऽधिगम्यते विवक्षोर्मुखतो भूम्नः. विवक्षोर्मुखतो भुम्नः बन्धेर्वाग्व्याहृतं तयोः. बन्धिर्वाव्याहृतं तयोः जले वै तस्य सुचिरम्. जले वै तस्य सुचिरम् निरोधः समजायत. निरोधः समजायत नासिके निरभिद्येता. नासिके निरभिद्येताम् धूयति नभस्वति. तो धूयति नभस्वति तत्र वायुर्गन्धवहः.
तत्र वायुर्गन्धवः घ्राणो नसि जिघृक्षतः घ्राणो नसि जिघृक्षतः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तमपानन्ति नरदेवमिवानुगाः प्राणेन क्षिपता क्षुत्रुट् अन्तराजायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नम् जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते विवक्षोर्मुखतो भुम्नः व्याहृतन्तयोः जले वैतस्य सुचिरम् निरोधः समजायत नासिके निरभिद्येताम् दोधूयति नभस्वति तत्र वायुर्गन्धवः घ्राणो नसि जिघृक्षतः. Yes. Thank you, Lalita Ma. Radha Krishnan ji for next 5 verses. यदात्मनि निरालोकम् यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिघृक्षतः आत्मनस्तज्जिघृक्षतः कर्णौ च निरभिद्येताम् कर्णौ च निरभिद्येताम् दिशश्रोत्रं गुणग्रहः दिशश्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्यलघुगुर्वोष्णशीतताम् वस्तुनो मृदुकाठिन्यल्लघुगुर्वोष्णशीतस्ताम् जिघृक्षतस्त्वं निर्भिन्नाः जिगृक्षदस्त्वग्निर्भिन्नाः तस्यां रोममहीरुहाः तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातः तत्र चान्दर्बहिर्वातः त्वचालब्धगुणो वृतः त्वजालब्धगुणो वृतः हस्तौ रुरुहस्तुस्तस्य हस्तौ रुरुहदुस्तस्य नानाकर्म चिकीर्षया नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयम् आदानमुभयाश्रयम् गतिं जिगीषतः पादौ गतिं जिगीषतः पादौ रुरुहातेऽभिकामिकाम् रुरुहादेभिकामिकाम् अध्यायज्ञस्वयं हव्यम् पद्भ्यां यज्ञः स्वयं हव्यम् कर्मभिः क्रियते नृभिः कर्मभिः क्रियते नृभिः. Two more verses. निरभिद्यत शिष्णो वै निरभिद्यदशिशिशनो वै प्रजानन्दामृतार्थिनः प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानाम् उपस्थ आसीत् कामानाम्
प्रियन्तदुभयाश्रयम् प्रियन्तदुभयाश्रयम् उत्सिसृक्षोर्धातुमलम् उत्सृक्षोर्धादुमलम् उत्सि sorry उत्सिसृक्षोर्धादुमलम् निरभिद्यत वै गुदम् निरभिद्यत वै गुदम् ततः पायुस्ततो मित्रः ततः पायुस्ततो मित्रः उत्सर्ग उभयाश्रयः उत्सर्ग उभयाक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्ताज्जिघृक्षतः कर्णौ च निरभिद्येताम् दिशः श्रोत्रं गुणग्रहः वस्तुतो मृदुकाठिन्य वस्तुतो मृदुकाठिन्य लघुर्गुर्वोष्णशीतताम् जिघृक्षतस्वङ्क निर्भिन्नाः 1 minute. Yeah. वस्तुनो मृदु काठिन्य लघु गुर्वोष्ण शीतताम् जिघृक्षतस्त्वं निर्भिन्नाः मृदुकाम्य गुर्वोष्णशीतताम् जिघृक्षतस्त्वन्निर्भिन्नाः तस्यां रोममहीरुहाः ततो वृतः हस्तौ रुरुहदुस्तस्य नानाकर्म चिकीर्षया तयोस्तु बलमिन्द्रश्च आदानमुपयाश्रयम् गदिं जिगीषद पादौ रुरुहादेभिकामिकाम् यज्ञस्वयं हव्यम् कर्मभिः क्रियते नृभिः निरभिन्द्यदशिशनो वै शिष्णः प्रजानन्दामृता निरभिद्यत शिष्णः निरभिद्यदशिशनः वै प्रजानन्दामृतार्तिनः उभस्त आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सिसृक्षोर्धादुमलम् निरभिद्यत वै गुदम् I didn't hear the last one. Could you say the last line? Tatah payustato. ततः पायुस्ततो मित्रः उत्सर्ग उभयाश्रयः Thank you, Radha Krishnanji. Rajamma. So we'll go up till 34 and then stop for today. Oh, what happened? My connection, because it's been raining like crazy over here since 2 days. Let us start from number 28. Go right up till 34. Asisrupsof puraf purya. आसिसुत्सुप्सोः पुरः पूर्या
नाभिद्वारमपानतः नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् पृथक्त्वमुभयाश्रयम् आदित्सोरन्नपानानाम् आधित्सोरन्नपानानाम् आसङ्कृत् कुक्ष्यन्त्रनाड्डयः आसन् कुक्षन्त्रनाडयः नद्यः समुद्राश्च तयोः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये तुष्टिः पुष्टिस्तदाश्रये निदिध्यासोरात्ममायाम् निधिध्यासोरात्ममायाम् हृदयम् निरभिद्यत हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च सङ्कल्पः काम एव च त्वक्चर्ममांसरुधिरमेदो मज्जास्ति धातवः त्वक्चर्ममांसरुधिरमेदो मज्जांस्ति मज्जास्ति धातवः भूम्यप्तेजो मया सप्त भूम्यप्तेजो मया सप्त प्राणो व्योमाम्बुवायुभिः प्राणो व्योमाम्भुवायुभिः गुणात्मकानीन्द्रियाणि गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा मनः सर्वविकारात्मा मनस् विसर्ग सकार बुद्धिर्विज्ञानरूपिणी बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपम् एतद्भगवतो रूपम् स्थूलन्ते व्याहृतं मया स्थूलन्ते व्याहृतं मया मह्यादिभिश्चावरणैः मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम् अष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनम् अनादिमध्यनिधनम् नित्यं वाङ्मनसः परम् नित्यं वाङ्मनसः परम् असि शुप्सोः पुरः पूर्या नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वमुभयाश्रयम् अदित्सोरन्नपानानाम् आसनं कुक्षन्त्रनाडयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये निदिध्यासोरात्ममायाम् हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः
काम एव च त्वक्चर्म मांसरुधिर मेधो मज्जास्तिथा तवः भूम्यप्तेजोमयः सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलन्ते व्याहृतं मया मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनम् नित्यं वाङ्मनसः परम्. Thank you, Rajamma. Thank you. We'll quickly read. We have just 5 minutes before daily Gita. Then the cosmic being bestirred himself. There arose from the space within his body the acuteness of the senses, strength of will, and strength of body as well. And from these sprang up Prana, the chief of all vital airs. Just as the attendants of a king follow him, even so the senses in all living beings are active when this prana is active, but cease to be active the moment this prana becomes inactive. With the free movement of the prana, the cosmic being has overcome with hunger and thirst. And the moment he felt inclined to eat and drink, mouth appeared in him in the first instance. From the Hari Om. Am I audible? Hari Om. Am I audible? Hari Om, am I audible? Yeah. Okay. And now Uh, you're audible. okay, till how much my meaning was heard? We couldn't hear anything from the beginning. You have to start. Oh, okay. From Then I what? then The I think prana. what we, You are explaining about the pranam. That from that onwards you have to start. okay, what we will do, we will pause over here because it's raining very heavily. The internet is so we will take up the meaning reading in the next class, finish the chapter also, and get into the third canto directly. And then we will fix up a convenient date for our because we will have to complete the chapter also to get the summary done. But others must have already so we'll fix at least the 3 weeks time should be enough, I guess so. But we'll see it in the next class. We'll end this abruptly today because it's going to go again. It's raining heavily. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. So we will wait for next week to complete this chapter also and the canto also, and then we take it up from there. Those who have heard yesterday's meditation, in that also my voice is at the moment you cannot hear, and it is so much of rain. It's tremendous. It's been 2 days. Okay, our area is quite safe, but other areas are submerged in water. So, listen. See you all, everyone, next week to complete this canto and rachana. Thank you, Varshaji. Hari Om Ji. Hari Om. Thank you, Ushaji. Thank you, Varshaji. Thank you, Ji. you. Hari Om. Thank you. Hari Om. Have a great one.